तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वान्यस्मिन् सपिण्डे स्थविरतरे जीवति। अन्यस्मिन् इत्युक्ते पूर्वोक्ताद् अन्यस्मिन् नाम ज्येष्ठभ्रातुः अन्यस्मिन् सपिण्डे स्थविरतरे जीवति सति पौत्रप्रभृतेः यदपत्यं जीवति तदेव युवसंज्ञं वा स्यात्। एकं जीवति ग्रहणम् अपत्यस्य विशेषणम्। द्वितीयं सपिण्डस्य स्थविरतरे जीवति सति इति सपिण्डस्य विशेषणम् एकं। जीवति इति सूत्रे विद्यमानम् अपत्यस्य विशेषणं भवति। अतः यदपत्यं जीवति तद्युवसंज्ञं भवति इति। तरब् निर्देशः उभयोः उत्कर्षार्थः। यत्र स्थविरतरे इति उक्तं। तरब् ग्रहणं किमर्थम् इत्युक्ते तत्र द्वयोर्मध्ये उत्कर्षकथनार्थं द्वौ वृद्धौ स्तः तत्र अत्यन्तं वृद्धः यः तस्य ग्रहणं तत्र करणीयमिति। स्थानेन वयसा च उत्कृष्टे पितृव्ये मातामहे भ्रातरिवा जीवति सति। स्थानेन उत्कृष्टः वयसा च उत्कृष्टः कः? पितृव्यः भवति, मातामहः भवति, अथवा भ्राता भवितुमर्हति। तादृशे स्थविरतरे जीवति सति यदपत्यं गोत्रप्रभृतेः तद्युवसंज्ञं भवति विकल्पेन। इदानीं गर्गस्य गोत्रापत्यं गार्ग्यः नाम गार्ग्यस्य अपत्यम् इत्युक्ते गर्गस्य युवापत्यमिति। गर्गस्य युवापत्यं गार्ग्यायणः गार्ग्यः वा इति पौत्रप्रभृतेः यदपत्यम्। पौत्रप्रभृति चेत् गोत्रं भवति, तस्य अपत्यं चेत् युवसंज्ञं स्यात्। तदपि एवं रूपेण सपिण्डे स्थविरतरे जीवति सति इत्यादिकमस्ति। अतः स्थविरे गर्गस्य गार्ग्यस्य नाम गर्गस्य युवापत्यम् इति तात्पर्यम्। गार्ग्यस्य अपत्यं नाम चतुर्थापत्यमिति। सः कः भवति? गार्ग्यायणः भवति। युवसंज्ञा भवति चेत् गार्ग्यायणः, युवसंज्ञा न भवति चेत् गार्ग्यः। अतः उभयथापि सिद्ध्यति। गर्गस्य युवापत्यमित्यर्थे गार्ग्यायणः इति भवति, गार्ग्यः इत्यपि भवति इत्यर्थः। स्थविरे इति किं नाम स्थविरतरे इति किमर्थम् इति चेत् स्थानवयोन्यूने गार्ग्यः एव। यदि स्थविरः अत्यन्तं वृद्धः नास्ति, वयोन्यूनमस्ति, स्थानेनापि सः निकृष्टः अस्ति, कनीयान् अस्ति, तर्हि तत्र तु गार्ग्य एव, गार्ग्यायणः इति न भवति। नाम केवलं
तत्र गार्ग्यः इत्येव प्रयोगः। जीवति इति किम्? मृते स्थविरतरे, तो स्थविरतरे जीवति इति उक्तम्। यदि स्थविरतरे मृते अथवा अपत्यं मृतं, मृते मृतः वा इति उक्तम्। यदि तत्र स्थविरतरः मृतः तदापि युवसंज्ञा न भवति। यदि अपत्यमपि मृतं, गार्ग्यस्य अपत्यम् इति वदामः, यदि चतुर्थापत्यं मृतं तदापि गार्ग्यः एव इत्यर्थः। अतः एतादृशाः सपिण्डे स्थविरतरे जीवति एवं रूपेण ये नियमाः सन्ति, ते सर्वेपि नियमाः भवन्ति चेदेव तत्र चतुर्थापत्यस्य युवसंज्ञा विकल्पेन भवति इति। एवं तत्र बालमनोरमापि ह्यः जाता अस्ति। कुत्रचित् सन्देहः अस्ति यत् पृच्छन्तु। सपिण्डाः के इत्युक्ते सप्तपुरुषाः भवन्ति। तत्र पितृवंशजाः अपि भवन्ति, पितृवंशे भवाः, मातृवंशे भवाः अपि भवन्ति। माता, मातामहः, एवं रूपेण तस्य पिता, एवं रूपेण तत्रापि वंशः भवति। अतः तत्र यः वृद्धः अस्ति सः स्थविरतरः। जीवति इति सप्तम्यन्तं तत्र सपिण्डे इति अन्वेति सप्तम्यन्तेन परिणामः। अतः तत्र स्थविरतरे जीवति सति इति सूत्रस्थं यद् जीवति पदमस्ति तत् तिङन्तमस्ति, क्रियापदमस्ति। तदपत्यन्वेति। अतः यदपत्यं जीवति तद्युवसंज्ञमिति तत्र तात्पर्यम्। एवञ्च भ्रातुः अन्यस्मिन् सपिण्डे वृद्धतमे पुरुषे जीवति सति पौत्रादेः यदपत्यं चतुर्थापत्यं तत् जीवदस्ति चेत् तदा युवसंज्ञा विकल्पेन भवति इति फलितार्थः। इदानीं तत्र एकमिति, एकं जीवति ग्रहणम् इति उक्तं खलु। एकमिति नाम अत्रत्यमित्यर्थः, सूत्रस्थमित्यर्थः। तद् अपत्यमित्यत्र अन्वयति। अतः यद् जीवति तद् अपत्यमिति क्रियापदम्। द्वितीयमिदस्ति नाम सूत्रात्, जीवति द्वंशे युवा इति सूत्रात् यत् जीवति इति पदमनुवर्तते तद् सपिण्डस्य विशेषणं भवति। अतः जीवति सपिण्डे इत्यर्थः। उभयोः उत्कर्षार्थः हेतुत्वसम्बन्धे षष्ठी, हेत्वर्थे षष्ठी वर्तते। उभय हेतुकः उत्कर्षवाचकः तरपित्यर्थः। उभय हेतुकोत्कर्षवाचकस्तरमित्यर्थः इति लिखितम्। नाम उभय हेतुकः अत्र तरप्रत्ययः इत्यर्थः। तदेव विवृणोति तत्र औत्कृष्ट्यं कथम्, उत्कृष्टता कथं वक्तव्या इति चेत् स्थानेन वयसा च उत्कृष्टता। स्थानतः उत्कृष्टः पितृव्यः, तस्य पितृस्थानीयत्वात् स्थानतः स्थानेन उत्कृष्टः भवति पितृव्यः, तस्य पितृस्थानीयत्वात्। वयसा उत्कृष्टः भवति मातामहः, अतः सः अपि उत्कृष्टः। भ्रातरीति सन्निहितत्वात् मातामह भ्रातरी इत्यर्थः। भ्रातरी इति सन्निहितत्वात् तत्र मातामह भ्रातरी इति
पितृव्ये मातामहे भ्रातरि इति उक्तम्। अतः सन्निहितत्वात् समीपे विद्यमानत्वात् मातामह भ्रातरि इत्यर्थः इति केचित् वदन्ति। परन्तु तथा वक्तुं न शक्यते। पितृव्यपुत्रे पितृव्यपुत्रः अपि भ्राता भवति। तत्र मातामहस्यैव भ्राता भवेत् इति नास्ति, पितृव्यस्यापि भ्राता भवितुम् अर्हति। अतः उभयथापि तत्र स्वीक्रियते। जीवति इति किम्? मृते मृतो वा गार्ग्ये वा इति उक्तम्। जीवति द्वयस्य किं प्रयोजनम् इत्यर्थः। यतोहि पूर्वसूत्रादपि जीवति इति अनुवर्तते, अत्र सूत्रापि पुनः जीवति इति ग्रहणमस्ति। द्वयोः किं प्रयोजनम् इति चेत् जीवति द्वयस्य किं प्रयोजनम् इत्यर्थः इति प्रश्नः। मृते मृतो वा गार्ग्य एव। मृते सपिण्डे चतुर्थः गार्ग्यः एव, न तु गार्ग्यायणः। मृतश्च चतुर्थः नाम जीवति सति इति सप्तम्यन्तं, तदा सपिण्डे मृते इत्यर्थः। जीवति यदपत्यं नाम यदपत्यं जीवति तद्जीवसंज्ञम् इति। जीवति इति क्रियापदमस्ति चेत् तदा मृतः चतुर्थः। जीवति पदं नास्ति चेत् तर्हि मृतस्यापि भवति, मृतेपि भवति, मृतः अपि भवति। तर्हि तत्र द्वयोरपि नाम मृतयोः सपिण्डे मृते वा अपत्यं मृतं चेद्वा तत्र गार्ग्यः एव इति, गार्ग्यः एव गार्ग्यः इत्येव रूपं स्यात्, न तु गार्ग्यायणः इति तस्य तात्पर्यम्। एवमेव तत्त्वबोधिन्यामपि इहत्यं जीवति पदं तिङन्तं न तु सप्तम्यन्तमिति व्याचष्टे। जीवदेवेति यः जीवति सः युवसमुद्रकः। यः जीवति नाम यत् चतुर्थापत्यं जीवति तद् युवसमुद्रकं भवति। मृतस्तु स्थविरतरे जीवत्यपि नाम मृतस्तु स्थविरतरे जीवत्यपि गार्ग्येव भवति। चतुर्थापत्यं मृतं, चतुर्थापत्यं पुमान् यदि मृतः परन्तु वृद्धः जीवति तदापि गार्ग्य एव, न तु गार्ग्यायणः इत्यर्थः। चतुर्थापत्यमपि जीवेत्, सपिण्डः अपि जीवेत्, तदा एव तत्र विकल्पेन युवसंज्ञा भवति इत्यर्थः। एकम् इहत्यमित्यर्थः, अत्रत्यमित्यर्थः। द्वितीयमिति अनुवर्तमानं सप्तम्यन्तम् इत्यर्थः। यदुक्तम् उभयोरिति तदेव विवृणोति। उभयोः उत्कृष्टार्थः इति उक्तं खलु, उत्कर्षार्थः इति तद् विवृणोति स्थानेन वयसा च इति। स्थानेन उत्कृष्टः, वयसा च उत्कृष्टः इति। मातामही भ्रातरि वा। सन्निहितत्वात् भ्रातरि इत्यस्य मातामह भ्रातरि इत्येवार्थः इति केचित्। भ्राता कस्य, पितृव्यस्य वा मातामहस्य वा इति चेत् तत्र नाम पितृव्यपुत्रो वा अथवा मातामह भ्राता वा इति कः इति चेत् तत्र केचन वदन्ति मातामह भ्राता इति, अन्ये केचन वदन्ति पितृव्यपुत्रः भ्राता। पितृव्यस्तु भ्राता भवितुं नार्हति, अतः पितृव्यपुत्रः भ्राता भवितुमर्हति, अतः पितृव्यपुत्रः भ्राता अत्र स्वीकरणीयः इति केचित्। एवं मातामह शब्दस्य समीपं वर्तते इति कारणेन मातामह भ्राता इति स्वीकरणीयम् इति केचित्। एवं रूपेण तत्र मतभेदो वर्तते। वृत्तौ तु पितृव्ये पितामहे भ्रातरि वा इति पाठः। वृत्तौ तावत् पितृव्ये पितामहे भ्रातरि इति उक्तम्। तत्र मातामहे इति शब्दः नोक्तः। वृत्तौ पितृव्य शब्दः, पितामह शब्दः, भ्राता इति शब्दश्च उक्तः। जीवति इति किमिति? जीवति इति किमिति? जीवति द्वयं किमर्थमिति प्रश्नः। जीवति द्वयं, जीवति सति जीवति इति क्रियापदं च द्वयं किमर्थमिति प्रश्नः। अत एव मृते मृतो वा इत्युत्तरं सङ्गच्छते।
जीवति इति किम् इति पृष्ट्वा मृते मृतो वा गार्ग्य एव इति उक्तं खलु। मृते इत्युक्ते मृते च पिण्डे स्थविरतरे इति सप्तम्यन्तं युज्यते। मृतो वा इत्यनेन मृतः यः चतुर्थापत्यं पुमान् अस्ति सः इति प्रथमान्तेन ज्ञायते। अतः उत्तरे यदुक्तं मृते मृतो वा इति सप्तम्यन्तमेकं प्रथमान्तमेकम् इति तद्युज्यते यदि उभयमपि अस्ति चेत्। नो चेत् केवलं जीवति इति क्रियापदमस्ति चेत् मृते गार्ग्य एव इति पङ्क्तिः न युज्यते। यदि केवलं मृते इति अस्ति नाम सपिण्डे स्थविरतरे जीवति इति सप्तम्यन्तमस्ति प्रथमान्तं नास्ति चेत् तत्र मृतो गार्ग्यः इत्यपि न युज्यते। अतः जीवति सति इति सप्तम्यन्तमपि अस्ति, यदपत्यं जीवति इति प्रथमान्तमपि अस्ति इत्यर्थः। भ्रातरि इदानीम् अन्यस्मिन् किम्, अन्यस्मिन् इत्युक्ते भ्रातुः अन्यस्मिन् इति उक्तं, नाम भ्राता न भवेत्। भ्रातरि इति किं, भ्रातरि जीवति जीवतः वा विकल्पः मा भूत्। नाम भ्राता जीवति, भ्राता जीवति तर्हि जीवतः चतुर्थापत्यस्य विकल्पः तत्र प्रत्ययः न भवेत् इति उत्तरं सङ्गत तत्र विकल्पो मा भूत् इति। एवञ्च जीवति तु वंशे युवा भ्रातरि जायसि एवं वान्यस्मिन् इति तत्र परस्परं कथं सम्बन्धः इति चेत् पूर्वसूत्रस्य अस्य सूत्रस्य च किं वैलक्षण्यं, ज्येष्ठे भ्रातरि जीवति कनीयान् चतुर्थादिः युवसंज्ञश्च स्यात् इति उक्तम्। पूर्वसूत्रं तु भ्रातरि जीवति, ज्येष्ठे भ्रातरि जीवति कनीयान् चतुर्थादिः इत्युक्ते कनीयान् मृतश्चेदपि, कनीयान् मृतः चेदपि तस्य युवसंज्ञा भवति इति। अनेन ज्येष्ठभ्राता न भवेत्, तादृशे अन्यस्मिन् जीवति सति पौत्रादेः अपत्यस्य युवसंज्ञा भवति इति द्वयोः तत्र वैलक्षण्यमस्ति। भ्रातरि जायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इत्यनयोः वैलक्षण्यमस्ति इति उच्यते। वृद्धस्य च इति वार्तिकमिदं मूले वृद्धस्य च पूजायाम् इति वाच्यम्। अस्तु, इदानीं वार्तिकं वदिष्यामि। कोऽपि सन्देहः अस्ति वा? एतावत्पर्यन्तं वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति सूत्रविषये दलप्रयोजनमपि जातम्। इदानीम् अग्रे वार्तिकम् आरभ्यते। तस्मात् पूर्वम् अस्य सूत्रस्य विषये कोऽपि सन्देहः अस्ति वा? पृच्छन्तु। महोदय, अत्र मूलपुरुषः अस्ति, तस्य युवापत्यं भवति वा? यथा मूलपुरुषः नास्ति परन्तु अनुजः जीवति इति, सः स्थविरतरः भवितुम् अर्हति वा? अनुजः जीवति कुत्र? वान्यस्मिन् इत्यत्र वा? मूलपुरुषस्य अनुजः जीवति परन्तु मूलपुरुषस्य युवापत्यं भवति वा? मूलपुरुषः नास्ति चेदपि यद् अनुजः अस्ति सः स्थविरतरः भवितुम् अर्हति वा? केन सूत्रेण? तदेव न ज्ञायते। अस्मिन् सूत्रे वा पूर्वसूत्रेण वा इति किञ्चित् भ्रमः अस्ति। इदानीं ज्येष्ठभ्राता जीवति तु वंशे युवा इति तु पूर्वमस्ति। वंशे पित्रादौ जीवति सति यदपत्यं चतुर्थादि तद्युवसमुच्चयमेव स्यात् न तु गोत्रसमुच्चयम् इति पूर्वमुक्तं खलु। तत्सामान्येन तत्र यदि मूलपुरुषः जीवति, पौत्रादेः यदपत्यमस्ति सः जीवति वा न वा, तथापि तस्य युवसंज्ञा भवति इति सामान्येन पूर्वमुक्तम्। एवं जीवति तु वंशे युवा इति सूत्रेण। एवं इदानीम् अत्र तु विशेषः कः विशेषः इत्युक्ते ज्येष्ठभ्राता जीवति, ज्येष्ठभ्राता जीवति, अन्ये सर्वे गताः। तस्मिन् समये किं भवति इति चेत् तत्र युवसंज्ञा भवति। ज्येष्ठभ्राता जीवति,
पूर्वं तावत् वंशे पित्रादौ जीवति सति इति उक्तं, सर्वेपि जीवन्ति तदा। इदानीं तु केवलं ज्येष्ठभ्राता जीवति, अन्ये तु गताः। तथापि तत्र चतुर्थापत्यमपि गतः चिन्तयतु, तदापि उपसंज्ञा भवति इति। ज्येष्ठ भ्रातरिजायसि इति सूत्रेण। नाम मूलपुरुषः जीवति, कनीय चतुर्थापत्यं गतं चेदपि तत्र जीवति वंशे युवा इति सूत्रेण भवितुमर्हति। अत्र अन्ये एकम् उदाहरणं दत्तमस्ति अष्टाध्यायी.com मध्ये महाभारतस्य। अत्र धृतराष्ट्रः अस्ति, परन्तु पाण्डुराजः नास्ति किल। परन्तु अर्जुनस्य प्रपौत्रः जीवति चेत् तस्य युवापत्यं भवति वा इति। इदानीं वंश्यः इति कथम् उक्तम्? कस्य? अर्जुनस्य प्रपौत्रः जनमेजयः यदस्ति तस्य युवापत्यं भवति वा? कस्मिन् जीवति? पाण्डुराज तु नास्ति किल, परन्तु तस्य ज्येष्ठभ्राता अस्ति, अतः युवापत्यं भवति वा इति। ज्येष्ठभ्राता इति तस्य नाम पुरोः वा? धृतराष्ट्रस्य? आमामाम्। धृतराष्ट्रस्य ज्येष्ठभ्राता वा कनिष्ठभ्राता वा? पाण्डु तु कनिष्ठः एव, अनुजः एव किल, ज्येष्ठः तु धृतराष्ट्रः एव। सत्यम्। अतः सः तु जीवति, अतः अर्जुनस्य प्रपौत्रः तस्य युवापत्यम् अनेन सूत्रेण भ्रातुः अन्यस्मिन् इति उक्तं खलु अग्रिमसूत्रे। अत्र भ्रातायुः जीवति भवितुमर्हति अवश्यम्। एवं तादृशम् अनुजः अस्ति चेदपि भवितुमर्हति वा इति मम प्रश्नः। सत्यम्। अनुज कनीयान् इति उक्तं खलु, अनुजः चेदपि भवति। एवं तदेव लिखितं खलु, कनीयान् अनुज इत्यर्थः। तदपि भवति। पौत्रादेः यदापत्यं खलु, तत्र सः तु अग्रजो वा अनुजो वा? मम प्रश्ने तु अनुजस्य विषये, परन्तु यद् दृष्टान्तं दत्तमस्ति तद् तु अग्रजविषये भवितुमर्हति। इदानीं कनीया एव वस्तुतः। कनीयान् इति अनुजः इति पदेन तत्र अग्रज अनुजभावः एव भवेत् इति नास्ति। एवमेवं सः अपि स्थविरतरः भवति वा? स्थविरतरः इति एव। एवमेवमेव स्थविरतरः भवति, परन्तु भ्रातुः अन्यस्मिन् इति उक्तं, अग्रिमसूत्रेण न भवति। भ्रातुः अन्यस्मिन् सपिण्डे इति उक्तं खलु, भ्रातृजायसे इति सूत्रेण एव वक्तव्यम्। एवम्। अनन्तरम् अस्तु, कोऽपि प्रश्नः अस्ति? अस्तु, अग्रे महान् विचारः अस्ति, तदग्रे अनुसरामि। इदानीं वृद्धस्य च पूजायामिति वाच्यम् इति वार्तिकम्। वृद्धस्य पूजायामिति वाच्यम्। किं नाम वृद्धम् इत्युक्ते, वृद्धं नाम गोत्रम् इत्यर्थः। तत् केन उक्तम् इत्युक्ते, गोत्रस्यैव वृद्धसंज्ञा प्राचीनाः गोत्रस्यैव वृद्ध इति व्यवहारं कुर्वन्ति स्म। अतः इदानीं वार्तिककारेण
तद् स्मरणार्थं वृद्धस्य च पूजायाम् इति उक्तं। नो चेत् गोत्रस्य च पूजायाम् इति वाच्यम् इति वक्तव्यमासीत्। अतः गोत्रस्यैव वृद्धसंज्ञा प्राचाम्, नाम वृद्धस्य गोत्रस्य युवसंज्ञा पूजायां गम्यमानायाम्। इदानीं गोत्रापत्यस्य युवसंज्ञा भवति तदा पूजायां गम्यमानायाम् इत्यर्थः। तत्र भगवान् गार्ग्यायणः इति युवसंज्ञा भवति किं भवति? तत्र युवसंज्ञायां यत् कार्यमुक्तं तत्सर्वं भवति। नाम तत्र फगादिकं यत्किमपि उक्तमस्ति तत्सर्वं कार्यं भवति इत्यर्थः। अतः गोत्रस्य वृद्ध युवसंज्ञायां युवसंज्ञाकार्याणि भवन्ति। अतः गोत्रस्य युवसंज्ञा पूजायामेव गम्यमानायां, नाम पूजार्थः आदरार्थः यदि भवति तदा एव गोत्रस्य युवसंज्ञा भवति। तत्र भवान् गार्ग्यायणः इति अस्ति। तत्र भवान् गार्ग्यायणः, तत्र भवान् इति पूज्यार्थे वर्तते। तत्र भवान् नाम आदरणीयः पूजनीयः। भवान् गार्ग्यायणः नाम गर्गस्य गोत्रापत्यम् इत्यर्थः। गर्गस्य गोत्रापत्यं नाम गोत्रं नाम वृद्धं, वृद्धस्यैव युवसंज्ञा भवति इति उक्तं। युवसंज्ञायां तत्र फक् प्रत्यये गार्ग्यायणः इति। गर्गस्य गोत्रापत्यम् इत्यर्थे इदानीं गार्ग्यायणः इति रूपम्। गोत्रस्यैव युवसंज्ञा खलु। अतः गोत्रशब्दस्य गार्ग्य इत्यस्य युवसंज्ञा भवति चेत् युवकार्याणि भवन्ति। अतः गर्गस्य गोत्रापत्यम् इत्यर्थे गार्ग्यायणः इति रूपम्। अतः तदेव उच्यते गोत्रप्रभृतिः तृतीयः अपि मन्यते इत्यर्थः। अतः अत्र गार्ग्यायणः इत्युक्ते तृतीयापत्यं गोत्रप्रभृति इत्यर्थः। नो चेत् गार्ग्यः इति भवेत्। गर्गस्य गोत्रापत्यं गार्ग्यः इत्येव भवति, परन्तु इदानीं पूजायां गर्गस्य गोत्रापत्यमपि गार्ग्यायणः इति तात्पर्यम्। पूजा इति किं? यदि पूजार्थः नास्ति तर्हि किं रूपं? गर्गस्य गोत्रापत्यं गार्ग्यः, गर्गादिभ्यो यन्यति एन् प्रत्ययो भवति। इदानीं बालमनोरमायां वृद्धस्य च इति वार्तिकमिदं तत्र वृद्धपदं विवृणोति गोत्रस्यैव वृद्धसंज्ञा प्राचामिति। गोत्रमेव वृद्धमिति प्राचीनाचार्याः व्यवहरन्ति इत्यर्थः। तथा च वार्तिकस्य फलितमर्थमाह गोत्रस्य युवसंज्ञा भवति पूजायां गम्यमानायाम् इति वार्तिकस्य तात्पर्यम्। उदाहरति तत्र भवान् गार्ग्यायणः इति। तत्र भवान् इति शब्दः किमर्थः इति चेत् पूज्यार्थं द्योतयति। अत्र गार्ग्यायणः इति पूज्यार्थे वर्तते इति बोधयितुम्। तां पूजां गोत्रप्रभृतिः तृतीयः अपि मन्यते। तृतीयः नाम तत्र गोत्रापत्यमित्यर्थः। तृतीयः नाम गर्गस्य गोत्रापत्यमपि इदानीं पूज्यः। अतः सः गार्ग्यायणो भवति इति तात्पर्यम्। अत्र युवसंज्ञाविधि सामर्थ्यात् स्वार्थे युवप्रत्ययो बोध्यः। नाम युवसंज्ञाविधि सामर्थ्यात् स्वार्थे युवप्रत्ययो बोध्यः। किमर्थमित्युक्ते इदानीं तृतीयापत्यमित्यर्थे गर्गस्य गोत्रापत्यमिति तत्र यञ् प्रत्ययः भवति। तर्हि यञ् प्रत्ययः भवति चेत् पुनः फक् प्रत्ययः कथं भवति? यतोहि गर्गस्य गोत्रापत्यम् इत्यर्थेव खलु, नाम गोत्रापत्यस्यैव खलु युवसंज्ञापि। गोत्रसंज्ञा भवति चेत् गार्ग्य इति, युवसंज्ञा भवति चेत् गार्ग्यायण इति। एवं रूपद्वयं कथं भवति? गर्गस्य गोत्रापत्यं गर्गस्य युवापत्यम् इति समानमेव खलु इदानीं पूज्यायाम् इत्यर्थे।
तर्हि गर्गस्य गोत्रापत्यं गर्गस्य युवापत्यम् इति पूज्यार्थे गार्ग्यः इति एव भवेत् खलु। गार्ग्यायणः इति कथं भवति इति चेत् अत्र गोत्रस्य युवसंज्ञा कथिता इति कारणेन गार्ग्य इत्यस्य अर्थे एव स्वार्थे एव फक् प्रत्ययोऽपि भवति। यतोहि गोत्रमित्यर्थे एव युवसंज्ञा खलु। तर्हि गोत्रम् इत्यर्थे एव इदानीं यन् प्रत्ययोऽपि भवति। तर्हि कस्मात् भवति इत्युक्ते गोत्रार्थे तावत् गर्गादिभ्यो यन् इति यन् जातः। तर्हि गार्ग्यशब्दः इदानीं गोत्रार्थे निष्पन्नः। तस्मिन्नेव अर्थे इदानीं युवसंज्ञापि भवति। तर्हि पुनः गर्ग इत्यस्मात् नास्ति गार्ग्य इत्यस्मादेव अक् प्रत्ययो भवति। तेन गार्ग्यायणः इति रूपं भवति इति अस्य वाक्यस्य तात्पर्यम्। अन्यथा एवं रूपेण प्रश्नः भवितुम् अर्हति इति। अनन्तरं यूनश्च कुत्सायां गोत्रसंज्ञेति वाच्यं। यूनः नाम युवापत्यस्य कुत्सायां गोत्रसंज्ञा भवति। इदानीं विपरीतं। पूर्वं तु गोत्रस्य एव संज्ञा उक्ता, इदानीं यूनः गोत्रसंज्ञा उच्यते। तत् कदा इत्युक्ते निन्दायां कुत्सायाम् इत्यर्थः। निन्दार्थे विपरीतं भवति। अत एव तत्र गार्ग्यो जाल्मः गार्ग्यो जाल्मः गार्ग्यः जाल्मः जाल्मः इति तत्र यः वृद्धान् अनादृत्य स्वातन्त्र्यं भजते तद्विषयमिदं। जाल्मः जारः एवं रूपेण यः वृद्धान् अनादृत्य अन्यथा व्यवहरति स्वातन्त्र्यं भजते स्वातन्त्र्यम् इच्छति तादृशः भवति जाल्मः। सः गार्ग्यो भवति। अत्र गार्ग्यः नाम गर्गस्य युवापत्यम् इत्यर्थः। गर्गस्य युवापत्यं नाम गार्ग्यायणः इत्यस्य स्थाने गार्ग्यः इत्येव भवति इति तत्र यूनार्थे नाम युवप्रत्ययम् इत्यर्थे गोत्रसंज्ञा एव भवति इति कृत्वा गोत्रे यत् यत् पदं भवति अथवा यः शब्दः भवति स एव शब्दः भवति, न तु गार्ग्यायणः इति। अतः गोत्रार्थे नाम युवार्थे यदि शब्दः विवक्ष्यते तर्हि युवप्रत्ययेन यद् रूपं सिद्ध्यति तद् सिद्ध्यति। अतः गार्ग्यायणः इति पूर्वं जातम्। इदानीं विपरीततया गोत्रस्यैव यूनः एव गोत्रसंज्ञा उच्यते। तर्हि गोत्रापत्ये यत् कार्यं नाम यः प्रत्ययः स एव तिष्ठति। अतः गार्ग्यः इत्येव नाम गर्गस्य युवापत्यं गार्ग्यः। कदा इत्युक्ते निन्दायां। गर्गस्य युवापत्यं गार्ग्यायणः कदा पूजायाम्। अतः पूजायां गार्ग्यायणः निन्दायां गार्ग्यः। एवं रूपेण भेदः अवगन्तव्यः इत्यर्थः। कुत्सा इति किं नाम कुत्सायाम् इति किं गार्ग्यायणः। यदि निन्दा नास्ति तर्हि गर्गस्य युवापत्यं गार्ग्यायणः इत्येव भवति, न तु गार्ग्यः। अतः निन्दा तत्र पूजायां तु गार्ग्यायणः निन्दायां तु गार्ग्यः इति रूपभेदः ज्ञातव्यः। अतः एवं रूपेणापि अर्थः भवति। केवलं गार्ग्यः इति कथयामश्चेत् गर्गस्य गोत्रापत्यम् इति मुख्यार्थस्तु भवति। तेन सह गार्ग्यः नाम गर्गस्य युवापत्यम् इत्यर्थोऽपि भवति, परन्तु निन्दायाम् इति वक्तव्यम्। गार्ग्यायणः इति गर्गस्य युवापत्यं गार्ग्यायणः इति सामान्येन भवति, परन्तु गर्गस्य युवापत्यं नाम गोत्रापत्यं गार्ग्यायणः इत्यपि भवति पूजायाम् इति तत्र वैशिष्ट्यमपि वक्तव्यम्। पूजायां गार्ग्यायणः इति गार्ग्यायणः नाम अप्रत्यये कृते भवति, नाम युव प्रत्यये कृते यद्रूपं तद्भवति, परन्तु गोत्रार्थः। गार्ग्यः इति वस्तुतः युवापत्यमित्यर्थः, परन्तु गोत्रप्रत्यये कृते यद्रूपं तद्भवति, परन्तु निन्दा इत्यर्थः। एवं रूपेण अर्थविशेषः अस्माभिः ज्ञातव्यो भवति।
इदानीं वृद्धस्य च इति वार्तिकमिदं तथा च यूनश्च इति अग्रिममपि नाम यूनश्च कुत्सायां गोत्रसमुज्ञे इति वाच्यम् इति तदपि वार्तिकमित्यर्थः। अवगतं वा? कोऽपि सन्देहः अस्ति? वृद्धस्य च पूजायामिति वाच्यम् यूनश्च कुत्सायां गोत्रसमुज्ञे इति वाच्यम् एवं रूपेण वार्तिकद्वयम्। एतत् सर्वं गोत्रसंज्ञाविधायकं युवसंज्ञाविधायकं च। अनन्तरं कोऽपि सन्देहः अस्ति वा कस्यापि? अवगतं महोदय। अनन्तरम् एको गोत्रे एकः गोत्रे इति नियमसूत्रमस्ति। गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति। इदानीं किं भवति, किमर्थम् एतत् सूत्रम् आगतम् इत्युक्ते इदानीम् उपगोः अपत्यम् औपगवः इति उक्तं। नाम तत्र गोत्रापत्यं विवाहपत्यं किमपि वा भवतु, औपगवः इति एकं रूपम् उक्तं। पुनः औपगवस्य अपत्यम् इति वयं पुनः कुर्मश्चेत् पुनः अत इन् इति भवेत्। अत इन् भवति चेत् किं भवति, औपगवि इति भवति। औपगवि इति इञ्जन्तं जातं खलु, तर्हि एनिञोश्च इति पुनः फक् प्रत्यये किं भवति, औपगवायन इति भवति। औपगवायन इति आकारान्तं जातं खलु, तर्हि पुनः अत इन् कुर्मः, औपगवायन इति जातम्, औपगवायनि पुनः फक् इन् खलु, पुनः फक् प्रत्ययः क्रियते, औपगवायनायन इति जातम्, अतः पुनः इदानीम् अकारान्तं जातं खलु, पुनः अत इन् कुर्मः, तर्हि औपगवायनायन एवमेव दीर्घपङ्क्तिः भवति, प्रत्ययमाला एव भवति। एतावत्पर्यन्तं तर्हि कति जनाः गताः, तर्हि तदपत्यं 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 तदपत्यम् इति कृत्वा इन् प्रत्ययं फक् प्रत्ययं फक् प्रत्ययम् इन् प्रत्ययम् एवं रूपेण कुर्वन्तः, तर्हि प्रत्ययमालामेव कुर्मः। तर्हि तर्हि मूलपुरुषः कः, किं रूपं, तर्हि एकं पुस्तकं प्रत्ययद्वयेन एव कर्तुं शक्यते। एकवाक्यमपि भवति, पुनः दीर्घं वाक्यम्, औपगवायनायनायनायनायन एवं कृत्वा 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 दीर्घवाक्यं भवेत्। अतः एतन्निवारणार्थमेव नियमसूत्रम् आरब्धम्। एको गोत्रे इति तात्पर्यं, स एव आशयः, परन्तु अत्र बहु व्याख्यानमस्ति, किञ्चित् एकाग्रचित्तेन श्रोतव्यम्। एको गोत्रे, गोत्रे एक एव अपत्यप्रत्ययः स्यात्। गोत्रे एकः एव अपत्यप्रत्ययो भवति। उपगोः गोत्रापत्यम् औपगवः, गर्गस्य गोत्रापत्यं गार्ग्यः, नडस्य गोत्रापत्यं नडादिभ्यः फक्, अतः नडस्य गोत्रापत्यं नाडायनः, गर्गादिभ्यो यञ् गार्ग्यः। एवं रूपेण तत्र विशिष्टप्रत्ययाः भवन्ति, केवलम् अण्प्रत्ययः इति इनि प्रत्ययः एव इति नास्ति। तत्तत् सूत्रेण ये ये प्रत्ययाः गोत्रार्थे उक्ताः, इदानीं गर्गस्य गोत्रापत्यं गार्ग्यः इति जातं, गर्गस्य युवापत्यं गार्ग्यायण इति उच्यते, पुनः अकारान्तं जातं खलु, तर्हि गार्ग्यायणस्य अपत्यं, गार्ग्यायणस्य गोत्रापत्यं, गार्ग्यायणस्य युवापत्यम् एवं रूपेण कृत्वा कृत्वा तत्र प्रत्ययमाला एव भवितुमर्हति। अतः तन्निवारणार्थमेव उच्यते गोत्रे एकः एव अपत्यप्रत्ययो भवति, अपत्यप्रत्ययः एक एव भवति इति। तेन प्रत्ययपरम्परा न भवति, उपगोः गोत्रापत्यं वा उपगोः विवापत्यं वा किमपि वा तत्र तस्यापत्यमिति सामान्यसूत्रेण अणैव भवति। पुनः औपगव इत्यस्मात् पुनः इन् इत्यादिकं नास्ति, एक एव प्रत्ययः इति कारणेन। पुनः तत्र गार्ग्यः गार्ग्यायणः इत्यादिषु प्रत्ययद्वयं भवितुं शक्यते। किमर्थम् इत्युक्ते तत्र गर्गादिभ्यो इन् इति यन् प्रत्ययः उक्तः गोत्रापत्यमित्यर्थे, तो विशिष्टः, गर्गादिगणपठितेभ्यः एव अयं प्रत्ययः उक्तः,
अतः पुनः तत्र एञ्योश्च इति फक् प्रत्ययोपि भवितुम् अर्हति। पुनः फक् प्रत्ययान्तात् पुनः इञ् वा एवं रूपेण भवितुम् नार्हति। यतोहि तत्र साक्षात् सूत्रेण बोधितौ एव तौ प्रत्ययौ द्वौ, गर्गादिभ्यो यञ् यञ्योश्च इति फक्, तावदेव। पुनः कियद्वा अपत्यं भवतु पुनः प्रत्ययो नास्ति इति तात्पर्यमस्ति। स एव सारः अत्र दीर्घः वर्तते, तावदेव। इदानीं बालमनोरमां पश्यामः। संख्याविशेषोपादाने तदितरसंख्याव्यवच्छेदस्य स्वभावसिद्धत्वात् एक एवेति गम्यते। गोत्रे एक एव, एकः इति उक्तम्। एकः कः इत्युक्ते संख्याविशेषोपादाने, नाम एकः इति संख्याविशेषोपादाने तदितरसंख्याव्यवच्छेदस्य इत्युक्ते पुनः द्वितीयादिकं नास्ति इति इतरसंख्याव्यवच्छेदस्य स्वभावसिद्धत्वात् एक एव इति उक्तं खलु, एकः एव इति, न द्वितीयः। तर्हि एतत् कथम् एक एव इति अर्थः कथं भवति इत्युक्ते एकसंख्याग्रहणेन द्वितीयादिसंख्यायाः व्यावृत्तिर्भवति इति कृत्वा एक एव इति वक्तुं शक्यते तात्पर्यम्। अपत्याधिकारात् प्रत्याधिकाराच्च अपत्यप्रत्ययः इति तद्विशेष्य लाभः। गोत्रे एकः एव इति, गोत्रे एकः इति सूत्रं, तर्हि तत्र अपत्यप्रत्ययः इति कथं सिद्ध्यति इति चेत् तस्यापत्यमिति अपत्याधिकार एव अस्ति, पुनः प्रत्ययः परश्च इति अधिकारोऽपि वर्तते। अतः तत्र अपत्यप्रत्ययः तस्यापत्यम् इति अपत्यार्थे प्रत्ययः, प्रत्ययः इति कथम् अधिकारः अस्ति, अतः अपत्यप्रत्ययः इति लभ्यते। एवं रूपेण एकः इत्यस्य एतद् विशेष्यं भवति, अतः तद्विशेष्य लाभः। तद्विशेष्य इत्युक्ते एक इति एकसंख्याविशेष्य लाभः, नाम अपत्यप्रत्ययः इति विशेष्यस्य लाभः उपलब्धिः इति। तदाह गोत्रे एकः एव अपत्यप्रत्ययः स्यादिति। औपगव इति उपगोः गोत्रापत्ये तस्यापत्यमिति अण्। औपगवः इति कथम्, उपगोः गोत्रापत्यम् इति तस्यापत्यमिति अण्। उपगोः अपत्यमपि औपगवः, उपगोः गोत्रापत्यमपि औपगवः, उपगोः युवापत्यमपि औपगवः भवति। अत्र अपत्यसामान्यम्, यतोहि अन्येन सूत्रेण कोऽपि प्रत्ययः अत्र न उक्तः, अतः त्रिषु अपत्येषु अपि समानं रूपं भवति अस्य शब्दस्य विषये। अनन्तरं गार्ग्यः इति कथं, गर्गस्य गोत्रापत्यम् इति गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययो भवति। नाडायनः इति नडस्य गोत्रापत्ये नडादिभ्यः फक् इति फक् प्रत्ययो भवति, अतः नाडायन इति रूपं भवति। फक् प्रत्यये आयनीये नीयः पठगजगां प्रत्यादीनाम् इति आयनादेशो भवति, अतः तत्र नाडायनः इति रूपं। गोत्रे एक एव अपत्यप्रत्ययः स्यात् इत्येव उक्तौ तु। एतावत्पर्यन्तम् अवगतं वा? कोऽपि सन्देहः अस्ति? नास्ति आं महोदय। किञ्चित् एकाग्रचित्तेन श्रोतव्यं, तेनैव अवगम्यते। इदानीं गोत्रे एकः एव प्रत्ययः स्यात्, एकः एव प्रत्ययः स्यात् इति उच्यताम्। एकः एव अपत्यप्रत्ययः इति मास्तु इति चेत् तदा तु अनन्तरापत्यप्रत्ययान्तात्, नाम गोत्रे एकः एव प्रत्ययो भवति इति वदामश्चेत् इदानीं किं भवति, उपगोः अनन्तरापत्यम् इति औपगव इति भवति। अनन्तरापत्यप्रत्ययान्त औपगवात्, औपगवशब्दात् इञ् प्रत्ययः न निवार्येत, इञ् प्रत्ययः न गच्छेत्, इञ् प्रत्ययः स्यात्। यतोहि गोत्रे एकः एव प्रत्ययः इति उक्तं खलु। इदानीं तु अत्र अनन्तरापत्यमिति तु न गोत्रम्, अपत्यमिति वदामः, अनन्तरापत्यमपि अपत्यं, गोत्रापत्यमपि अपत्यं, युवापत्यमपि अपत्यमेव भवति। इदानीं किम् उच्यते, गोत्रे एकः एव प्रत्ययः इति उच्यते। तर्हि इदानीम् अनन्तरापत्यम् इति तु गोत्रापत्यं नास्ति, अतः अनन्तरापत्यम् इत्यर्थे यः औपगवशब्दः तस्यापत्यमिति सूत्रेण निष्पाद्यते, तस्मात् पुनः अतैन् इति कर्तुं शक्यते। यतो औपगव इति इदानीम् अकारान्तं जातं, पुनः इदानीं गोत्रापत्यम्
नाम अनन्तरापत्यस्य अपत्यं नाम मूलपुरुषस्य तृतीयापत्यं गोत्रापत्यं तस्मिन् अर्थे औपगवशब्दात् इन् प्रत्ययः स्यात् किमर्थमिति चेत् नियमस्य सजातीयविषयतया गोत्रप्रत्ययान्तादेव गोत्रप्रत्ययः वार्येत यतोहि गोत्रे एकः एव प्रत्ययः इति नियमस्य सजातीयविषयत्वात् गोत्रे ये बहवः प्रत्ययाः प्राप्नुवन्ति चेत् तदा एक एव प्रत्ययः इत्यर्थः स्यात् गोत्रे एकः प्रत्ययः इत्युक्ते गोत्रार्थे यः प्रत्ययः प्राप्तः सः एकः एव नाम ये प्रत्ययाः प्राप्ताः तत्र एक एव इति स्यात् इदानीं तथा नोच्यते गोत्रे एक एव अपत्यप्रत्ययः अपत्यप्रत्ययः इति कथनेन उपगोः गोत्रापत्यं तत्र उपगवः पुनः तस्मात् इञ् न शक्यते यतोहि गोत्रापत्यम् इत्यर्थे एव अण् प्रत्ययः कृतः पुनः तत्र उपगव इत्यस्मात् गोत्रापत्यम् इत्यर्थे इञ् प्रत्ययो न भवति यतोहि गोत्रे एक एव अपत्यप्रत्ययः इति उक्तम् अपत्यप्रत्ययः कः इति चेत् एवं रूपेण तत्र गोत्रापत्ये यः ये प्रत्ययाः प्राप्ताः तत्र एकः इत्येव न स्यात् तत्र तथा चेत् तत्र इदानीम् अनन्तरापत्यादपि ये औपगवशब्दात् गोत्रापत्यमित्यर्थे यः इन् प्रत्ययः उक्तः सः अपि प्राप्येत अतः गोत्रे एकः एव प्रत्ययः इति चेत् औपगवी इति अनिष्टं प्राप्नोति गोत्रे एकः एव अपत्यप्रत्ययः इति वदामः तर्हि उपगोः अपत्यमिति अपि औपगवः उपगोः गोत्रापत्यमित्यपि औपगवः उपगोः युवापत्यम् इत्यपि तत्र औपगवः इति एकमेव रूपं भवति यतोहि तत्र उपगुशब्दविषये अन्येन केनापि सूत्रेण तत्र अपत्यार्थे प्रत्ययः नोक्तः यतोहि उपगु इति अतैन् इति न प्रवर्तते अन्यत्र गणेष्वपि अयं शब्दः नास्ति अतः तस्यापत्यमिति सूत्रेण सामान्यापत्ये अर्थे तत्र अण् प्रत्ययो भवति येन उपगोः गोत्रापत्यमित्यर्थेऽपि औपगवः इत्येव एवं रूपेण विशेषः अतः अपत्यग्रहणमित्याहुः नियमस्य सजातीयविषयतया नाम गोत्रे एकः प्रत्ययः इत्युक्ते गोत्रे यदि बहवः प्रत्ययाः प्राप्यन्ते तदा एक एव प्रत्ययः इति स्यात् तदा तु गोत्रप्रत्ययान्तादेव गोत्रप्रत्ययः निवर्तेत अनन्तरापत्यात् तत्र अपत्यम् इत्यर्थे औपगवशब्दात् इन् प्रत्ययस्य निवृत्तिः न स्यात् इति तस्य तात्पर्यम् अतः अपत्यग्रहणमित्याहुः ननु एकस्मिन् गोत्रे युगपत् अनेकप्रत्यया प्रसक्तेः व्यर्थमिदं सूत्रम् भवतु नाम गोत्रापत्यं गोत्रापत्यमिति बहुवारम् उच्यतां नाम परन्तु युगपत् एकस्मिन्नेव समये अनेकेषां प्रत्ययानां प्रसक्तिरेव नास्ति तर्हि एको गोत्रे इति नियमसूत्रं किमर्थं व्यर्थमेव खलु इति चेत् मैवम् एवं न वक्तव्यम् एको गोत्रे इति नियमसूत्रम् आवश्यकमेव किमर्थम् आवश्यकम् इति चेत् अपत्यशब्दो हि पुत्रे एव रूढः इत्येकः पक्षः अयं पक्षः पूर्वमपि उपस्थापितः अपत्यमिति शब्दस्य तत्र आत्मजस्ता यस्सूनुः सुतः पुत्रस्त्रियां त्वमी तस्मिन् कोशे अपत्यं नाम पुत्रः इति उक्तम् सन्ततिर्गोत्रजनन इत्यादिषु सन्तानम् इति अर्थे अपत्यशब्दस्य प्रयोगः कृतः अतः पक्षद्वयम् अस्माभिः पूर्वमेव उक्तमस्ति अपत्यशब्दो हि पुत्रेव रूढः इति एकः पक्षः पुत्रादि साधारणः सामान्यापत्यम् इति अन्यः पक्षः इति पक्षद्वयमस्ति तत्र प्रकृतसूत्रे भाष्ये एव स्पष्टमस्ति तदेतद् अपत्यं पौत्रप्रभृति सूत्रव्याख्यावसरे प्रपञ्चितमञ्च अस्माभिः अयं विचारः तत्र
प्रकृतसूत्रभाष्ये नाम एको गोत्र इति सूत्रभाष्ये एव स्पष्टम्। अयं विचारः अस्माभिः तत्र अपत्यं पौत्रप्रभृति इति व्याख्यावसरे विस्तृतम् इति उक्तं। तत्र प्रथमपक्षः नाम अपत्यं नाम पुत्रः। पुत्रः इत्युक्ते अनन्तरापत्यम् इति तात्पर्यम्। प्रथमपक्षे उपगोः पौत्रे, उपगोः पुत्रः न, उपगोः पौत्रः सः अपत्यप्रत्ययेन बुबोधयिषिते सति तस्य उपगुपुत्रापत्यस्य नाम उपगोः पुत्रः तस्य पुत्रः नाम उपगोः पौत्रः इति तात्पर्यम्। अतः उपगोः पौत्रे प्रत्ययेन बुबोधयिषिते नाम अपत्यप्रत्ययेन वक्तव्यमस्ति। तदा तु किं भवति, इदानीम् उपगुं प्रति तृतीयापत्यं यदस्ति तद् अपत्यमेव नास्ति खलु। तृतीयापत्यं यदस्ति तद् द्वितीयस्य अपत्यम्, अपत्यं नाम पुत्रः इत्यर्थः। अतः उपगोः पौत्रः यः अस्ति सः उपगोः पुत्रः नास्ति, उपगोः अपत्यं नास्ति। यदि वयम् अपत्यमिति शब्दस्य रूढ्यर्थमादाय पुत्रः इत्यर्थे प्रयोगं स्वीकुर्मः तर्हि उपगोः पौत्रः इत्यर्थे नाम उपगोः तृतीयापत्यम् इत्यर्थे तत्र प्रत्ययः एव न स्यात्। यतोहि उपगुं प्रति तृतीयापत्यस्य पुत्रत्वमेव नास्ति। अतः उपगुपुत्रापत्यस्य नाम उपगोः पुत्रस्य पुत्रस्य उपगुं प्रति अपत्यत्वाभावात् तस्यापत्यमित्यण न संभवति। अवगतम्? ततश्च अनन्तरम् उपगुपुत्रे वाच्ये या उपगोः पुत्रः अस्ति नाम द्वितीयापत्यम्, उपगोः पुत्रे वाच्ये तस्यापत्यमित्यण, तस्यापत्यम् इति सूत्रेण अण्प्रत्ययो भवति इदानीं। यतोहि उपगोः अपत्यं खलु, अपत्यं नाम पुत्रः, तर्हि उपगोः पुत्रः इत्यर्थे तस्यापत्यम् इति सूत्रेण अण्प्रत्ययो भवति। तर्हि औपगव इति शब्दः निष्पादितः। इदानीं तत्र औपगवस्य अपत्यं, यतो अपत्यं नाम पुत्रः खलु, नाम इदानीम् उपगोः तृतीयापत्यं जातं। तर्हि उपगोः अपत्यम् अनन्तरापत्यम् औपगवः, औपगवस्य अपत्यं नाम तृतीयापत्यम् इति तस्मिन् अर्थे नाम वस्तुतः उपगोः तृतीये गोत्रे विवक्षिते इति, नाम तृतीयापत्ये विवक्षिते। औपगवशब्दात् अत इञ् इति इञ् प्रवर्तेत, यतोहि तत्र उपगोः अपत्यमित्यर्थे औपगवः नाम उपगोः पुत्रः औपगवः। औपगवः औपगवशब्दात् तदपत्यमित्यर्थे पुनः अत इञ् इति इञ् प्रत्ययः। तर्हि किं जातम्, औपगविः इति जातम्। औपगविः इत्यनेनैव उपगोः तृतीयः बोधनीयः स्यात्। यदि अपत्यमिति शब्दस्य अर्थः पुत्रः इति स्यात् तर्हि औपगविः इति गोत्रापत्यमित्यर्थे रूपं स्यात् इति आक्षेपः। एवञ्च उपगोः तृतीये विवक्षिते उपगोः अण् औपगवात् इञ् इति प्रकृतिद्वयात् प्रत्ययद्वयम् अनिष्टं स्यात्। प्रकृतिद्वयात् नाम उपगोः इत्यस्मात् औपगव इति प्रथमा प्रकृतिः, पुनः औपगव इत्यस्मात् इञ् इति द्वितीया प्रकृतिः। एवं प्रकृतिद्वयं प्रत्ययद्वयम् अण् इञ् इति प्रकृतिद्वयं प्रत्ययद्वयम् इति कृत्वा अनिष्टं स्यात्। तत्र यद्यपि उपगोः अण् इष्टः, तत्र यद्यपि उपगोः अण् प्रत्ययः इष्टः, तथापि उपगोः तृतीये विवक्षिते नाम पौत्रः इत्यर्थे विवक्षिते अनिष्टम् इञ् प्रत्ययम् अण् प्रत्ययः जनयति इति सोऽपि अनिष्टः एव। नाम उपगोः अपत्यम् अथवा गोत्रापत्यम् इत्यर्थे अण् प्रत्ययस्तु इष्टः, इञ् प्रत्ययः नेष्टः। अतः अण् प्रत्ययः इञ् प्रत्ययम् अनिष्टमपि जनयति। अतः यः अनिष्टं जनयति सोऽपि अनिष्ट एव। यद्यपि उपगोः अपत्यमित्यर्थे अण् प्रत्ययः इष्टः, उपगोः अपत्यं वा गोत्रापत्यं वा इत्यर्थे अण् प्रत्ययः इष्टः, परन्तु सः एव इष्टः अनिष्टमपि जनयति।
अनिष्टः कः? इञ् प्रत्ययः। यः इष्टः अण् प्रत्ययः अनिष्टम् इञ् प्रत्ययं जनयति इति कृत्वा सः इष्टः अण् प्रत्ययोऽपि अनिष्ट एव। यतोहि सः अनिष्टमेव जनयति खलु। यथा दुष्टस्य पोषयिता दुष्टः भवति तद्वत् तत्र वस्तुतः सः दुष्टः न, परन्तु सः दुष्टं पोषयति, तर्हि सोऽपि दुष्ट एव। यथा इदानीं तत्र आतङ्कवादिनां कृते साहाय्यं कुर्वन्ति, तेऽपि दुष्टाः एव। तद्वत् वस्तुतः ते आतङ्कवादिनः न, परन्तु आतङ्कवादिनः पोषयन्ति, तर्हि तेऽपि दुष्टाः। तद्वत् यद्यपि इण् प्रत्ययः इष्टः अण् प्रत्ययः इष्टः, परन्तु स एव अण् प्रत्ययः अनिष्टम् इञ् प्रत्ययमपि जनयति, अतः सोऽपि अनिष्टो भवति। अतः अत्र इदानीं निवारणार्थं तादृशं तत्र अनिष्टं निवारणीयमिति कृत्वा एको गोत्रे इत्यत्र किम् इति अग्रे उच्यते। तथा च तत्र अनिष्टप्रत्ययद्वयनिवृत्तये एको गोत्रे अपत्यप्रत्ययः स्यादिति अनपत्येऽपि उपगोः तृतीये, नाम उपगोः तृतीयापत्यं यदस्ति तत्तु उपगोः अनपत्यमेव। यतोहि अपत्यं नाम पुत्रः इत्यर्थः। इदानीं उपगोः तृतीयापत्यं यदस्ति तद् उपगोः अपत्यं नास्ति, अतः अनपत्येऽपि उपगोः तृतीये अपत्यप्रत्ययः विधीयते। वस्तुतः अपत्यप्रत्ययः अत्र इष्टः अस्ति। स च वस्तुतः अणेव। सः प्रत्ययः कः अत्र इत्युक्ते उपगोशब्दविषये अणेव, न तु इञ्। कथम् इति चेत् उपगोः तृतीयापत्यमित्यर्थे उपगुशब्दात् इञ् प्रत्ययः भवितुं न शक्यते, यतोहि अदन्तत्वाभावात्। विहिते च तस्मिन्, नाम यदि अण् प्रत्ययं कुर्मः तर्हि औपगवात् इञ् अपि निवर्तते। नाम इदानीं विहिते च तस्मिन् औपगवात् इञ् निवर्तते। गोत्रे बुबोधयिषिते एकस्य, नाम विहिते च तस्मिन् इत्युक्ते सूत्रे, तस्मिन् सूत्रे सति औपगवात् इञ् निवर्तते। नाम गोत्रे एक एव प्रत्ययः इति उक्तं खलु, अतः पुनः औपगवशब्दात् इञ् निवर्तते। अतः गोत्रे बुबोधयिषिते एकस्यैव अपत्यप्रत्ययस्य विधेः, अतः प्रत्ययद्वयमाला निवर्तते। अतः औपगवशब्दात् पुनः इञ् प्रत्ययो न भवते, अतः प्रत्ययद्वयमाला निवर्तते। एवम् उपगोः चतुर्थे विवक्षिते तस्य, नाम चतुर्थापत्यस्य उपगुं प्रति तत्पुत्रं प्रति, नाम उपगोः अपत्यमिदस्ति तत्पुत्रं प्रति तत्र प्रत्यय प्रति उपगुं प्रति तत्पुत्रं प्रति च अपत्यत्वाभावात्। अपत्यं नाम कः अर्थः? पुत्रः इत्येव चलति इदानीम्। अतः उपगोः गोत्रापत्यम् इति वदामश्चेदपि सः अपत्यं नास्ति, उपगोः युवापत्यम् इति वदामश्चेदपि सः अपत्यं नास्ति, यतोहि अपत्यं नाम पुत्रः इत्येव अर्थः। अतः तत् सर्वम् इदानीं न प्रवर्तते, सर्वम् अनिष्टं भवति। अतः प्रत्ययत्वाभाव अपत्यत्वाभावात् पौत्रं प्रत्येव अपत्यत्वात्, पौत्रं प्रत्येव युवापत्यमिति अपत्यं भवति। अतः औपगवि शब्दात् उपगोः अपत्यम् औपगवः, औपगवस्य अपत्यम् औपगविः, नाम गोत्रापत्यम्। तस्माद् युवापत्यमित्यर्थे औपगवि शब्दात् यनिनोश्च इति फकी प्रकृतित्रयाद् अनिष्टाः औपगवायन इति तत्र प्रत्ययमाला स्यात्, अनिष्टा प्रत्ययमाला स्यात्। नाम उपगोः अपत्यम् औपगवः, औपगवस्य अपत्यम् औपगविः, औपगवेः अपत्यम् औपगावयन इति मया पूर्वम् उक्तमासीत् खलु, तथा प्रत्ययमाला इदानीम् आरभ्यते। तथैव पुनः पञ्चमे चतुर्थे तु औपगवायन इति जातम्। उपगोः पञ्चमापत्यं, चतुर्थापत्यं तु औपगवायन इति जातम्। पञ्चमापत्यं किं भवति? उपगोः पञ्चमे विवक्षिते तु औपगवायन शब्दात् इनि औपगवायनिः इत्येवं प्रकृतिचतुष्टयात्, नाम औपगवायनि इति प्रकृतिचतुष्टयात् पुनः प्रत्ययचतुष्टयमाला,
नाम इनिः उपगवायनि पुनः फक् पुनः इन् एवं रूपेण पुनः प्रत्ययमाला आरभ्यते। तर्हि षष्ठे औपगवायनि शब्दात् पुनः फकि औपगवायनायन इत्येवं प्रकृतिपञ्चकात् पुनः पञ्चप्रत्ययाः स्युः। एवमेव प्रत्ययपरम्परा भवति। तर्हि एवं रूपेण तदेवं भगिन्योः नाम प्रत्ययः इति प्रत्ययः इति कृत्वा परम्परायां मूलप्रकृतेः उपगोः यः मूलपुरुषः अस्ति उपगु इति स एकः एव इदानीं स्थितः अस्ति। अन्यत्र सर्वत्रापि तत्प्रत्ययेन प्रत्यये रूपान्तरं रूपान्तरम् एवं रूपेण जायते प्रत्ययमालायां। तर्हि मूलपुरुषस्य उपगोः शततमे गोत्रे नाम तत्र नवनवत्यनन्तरं शततमे गोत्रे विवक्षिते एकोनशतात् प्रकृतिभ्यः नाम शततमः प्रत्ययः विवक्षते चेत् एकोनशततमी प्रकृतिः भवति। एकोनशतात् प्रकृतिभ्यः एकोनशतम् अनिष्टप्रत्ययाः स्युः। एवं रूपेण फक् इन् फक् इन् फक् इन् फक् इन् एवं रूपेण तत्र अनिष्टप्रत्ययाः भवन्ति। अत्र तृतीयप्रभृति कस्मिंश्चित् गोत्रे विवक्षिते एतत् एतावत् भवतु पुनः श्वः वदिष्यामि। अतः एतावत्पर्यन्तं किं जातम् इत्युक्ते इदानीं तदपत्यम् इति कृत्वा तत्र प्रत्ययमाला एव प्रवर्तते। प्रत्ययमाला भवति चेत् इदानीं शतपर्यन्तं स्वीकुर्मश्चेत् तर्हि तत्र एकोनविंशतिः प्रत्ययाः अनिष्टाः प्राप्नुवन्ति मूलशब्दात्। प्रत्ययमाला एव भवेत्। दीर्घं वाक्यं स्यात् अनिष्टं स्यात् प्रयोक्तुमेव न शक्यते। अत एव नियमसूत्रम् एतत् आवश्यकमिति इदानीम् उपगोः अपत्यं शब्दस्य पुत्रः इत्यर्थे एवं रूपेण दोषः। इदानीम् अपत्यमिति शब्दस्य सन्तानं पुत्रादि साधारणः इत्यर्थः स्वीक्रियते चेदपि एवमेव प्रत्ययपरम्परा आरभ्यते इति अग्रे विचारः अस्ति। तत् पुनः मङ्गलवासरे वदिष्यामि। महोदय एकः प्रश्नः अस्ति अत्र। भवान् उक्तवान् अत्र अपत्य इति अभावात् इति उक्तं, परन्तु पूर्वं वयम् अपत्य इति शब्दस्य शक्त्यार्थमपि उक्तं, तत् अत्र न अन्वेति वा? तदेव तत्र पुत्रादि साधारणः इत्यर्थः नास्ति। इदानीम् अपत्यं नाम पुत्रः इत्येव। पुत्रः इत्युक्ते अनन्तरापत्यम्। इदानीं मम पिता अस्ति तर्हि पितुः मम पुत्रः यः अस्ति सः पुत्रः नास्ति। तत्र अपत्यम् इत्यस्य कः अर्थः? पुत्रः इत्यर्थः, आत्मजः इत्यर्थः, तनयः तदेव सूनुः। शक्त्यार्थः इति वयं ग्रहीतुं शक्यते वा? हा? अपत्यम् इति शक्त्यार्थे एव इति। शक्त्या एव अर्थद्वयमस्ति। शक्त्या एव साक्षादपत्यमिति एकः अर्थः, शक्त्या एव अपत्य सन्तानमित्यपि अर्थः। शक्त्या एव अर्थद्वयमस्ति। तदा एव तदा तत्र पक्षद्वयमाधत्ते एव इदानीं तत्र सन्देहः क्रियते। अस्तु महोदय, अवगतम्। अवगतं वा? शक्त्या एव, तत्तु लक्षणम्। ओके। एवमेव प्रत्ययपरम्परा भवति। अतः नियमसूत्रमारब्धम् एकैव प्रत्ययः। तावत् समाप्तम्। ओके, अस्तु पुनः अग्रिम यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। शारदां
प्रणमामि